ॐ सौवर्णासन संस्थितां त्रिनयनयुतां पीतांशुकोल्लासिनीं हेमाभाङ्गरुचिं शशाङ्कमुकुटां सच्चम्पकस्रयुगताम् हस्तैर्मुद्गरपाशवज्ररसनः सम्बिभ्रतिं भूषणैः व्याप्ताङ्गीं बकुलामुखीं त्रिजगतां संस्तम्भिनीं चिन्तयेत्। विनियोगः। ॐ अस्य श्री बकुलामुखी ब्रह्मास्त्रमंत्र कवचस्य भैरवऋषिः विराट छन्दः श्री बकुलामुखी देव्यः क्लीं बीजम् ऐं शक्तिः श्रीं कीलकं मम मन अभिलाषितिः कार्यसिद्धि विनियोगः। बकुलामुखी कवचम्। ॐ शिरो में पातु ॐ ह्रीं ऐं श्रीं क्लीं पातु ललाटकं सम्बोधनं पदं पातु नेत्रे श्रीबकुलाननेः। श्रुतौ मम रिपुं पातु नासिकां नाशयत्वयां पातु गण्डौ सदा मामैश्वर्याण्यन्तं तु मस्तकं देहि द्वन्द्वं सदा जिह्वां पातु शीघ्रं वचो मम कण्ठदेशं मनः पातु वाञ्छितं बाहुमूलकम् कार्यं साधयद्वन्द्वं तु करो पातु सदा मम मायायुक्ता तथा स्वाहा हृदयं पातु सर्वदा। अष्टाधिकं चत्वारिंशदण्डाढ्यां बकुलामुखी रक्षां करोतु सर्वत्र गृहेरण्ये सदा मम ब्रह्मास्त्राख्यो मनुः पातु सर्वाङ्गे सर्वसन्दिशो मन्त्रराज सदा रक्षां करोतु मम सर्वदा। ॐ ह्रीं पातु नाभिदेशं कटी मे बगलावतो मुखीवर्णद्वयं पातु लिङ्गं मे मुष्कयुग्मकं जानुनि सर्वदुष्टानां पातु मे वर्णपञ्चकं वाचं मुखं तथा पादं षड्वर्णः परमेश्वरी जङ्घायुग्मे सदा पातु बगला रिपुमोहिनी स्तम्भयेति पदं पृष्ठं पातु वर्णत्रयं मम जिह्वावर्णद्वयं पातु गुल्फो मे कीलयेति च पादोर्ध्वः सर्वदा पातु बुद्धिं पादतले मम विनाशय पदं पातु पादाङ्गुल्योर्नखानि मे ह्रीं बीजं सर्वदा पातु बुद्धीन्द्रियावचांसि मे सर्वाङ्गं प्रणव पातु स्वाहा रोमाणि वेवतो ब्राह्मे पूर्वदले पातु चाग्नेयां विष्णुवल्लभा माहेशी दक्षिणे पातु चामुण्डा राक्षसैवतो कौमारी पश्चिमे पातु वायव्ये च पराजिता वाराही चोत्तरे पातु नारसिंही शिवेवतो ऊर्ध्वं पातु महालक्ष्मीः पाताले शारदावतो इत्यष्टौ शक्तयः पान्तौ सायुधाश्च सवाहनाः राजद्वारे महादुर्गे पातु मां गणनायकः श्मशाने जलं मध्ये च भैरवश्च सदावतो विभुजा रक्तवसनः सर्वाभरणभूषितः योगिन्यः सर्वदा पान्तु महारण्ये सदा मम इति ते कथितं देवी कवचं परमाद्भुतं फलश्रुतिः। श्रीविश्वविजयं नाम कीर्ति श्रीविजयप्रदाम् अपुत्रो लभते पुत्रं धीरं शूरं शतायुषाम् निर्धनो धनमाप्नोति कवचस्यास्य पाठतः जपित्वा मन्त्रराजं तु ध्यात्वा श्रीबकुलामुखीं पठेदितं हि कवचं निशायां नियमात्तु यः यत् यत् कामयते कामं साध्यासाध्ये महीतले तत् यत् काममवाप्नोति सप्तरात्रेण शङ्करी गुरुं ध्यात्वा सुरां पीत्वा रात्रौ शक्तिसमन्वितः कवचं यः पठेद्देवी तस्य आसाध्यं न किञ्चन यं ध्यात्वा प्रजपेन मन्त्रं सहस्रं कवचं पठेत् त्रिरात्रेण वशं यान्ति मृत्यो तन्नात्र संशयः लिखित्वा प्रतिमां शत्रुः सतालेन हरिद्रयः
लिखित्वा हृदि तन्नाम तं ध्यात्वा प्रजपेन्मनुम् 21 दिनं यावत् प्रत्यहं च सहस्रकाम् जपत्वा पठेत्तु कवचं 24 वारकाम् संस्तम्भं जायते शत्रोर्नात्र कार्या विचारणा विवादे विजयं तस्य संग्रामे जयमाप्नुयात् श्मशाने च भयं नास्ति कवचस्य प्रभावतः नवनीतं चाभिमन्त्र्य स्त्रीणां सद्यान्महेश्वरी वन्ध्यायां जायते पुत्रो विद्याबलसमन्वितः श्मशानाङ्गारमहादाय भौमे रात्रो शनावथ पादोदकेन स्पृष्ट्वा च लिखेत् लोहशलाकया भौमो शत्रोस्वरूपं च हृदि नाम समालिखेत् हस्तं तद्वये दत्त्वा कवचं तिथिवारकम् ध्यात्वा जपेन्मन्त्रराजं नवरात्रं प्रयत्नतः म्रियते च्वरदाहेन दशमेन्नीन संशयः ऊर्जपत्रेष्वितं स्तोत्रम् अष्टगन्धेन संलिखेत् धारयेत् दक्षिणे बाहौ नारी वामभुजे तथा संग्रामे जयमाप्नोति नारी पुत्रवती भवेत् ब्रह्मास्त्रदीन् शस्त्राणि नैव कृतं त्वितं जनम् सम्भोज्य कवचं नित्यं पूजायाः स्फलमालभेत् बृहस्पति समो वापि विभवेदनदोपमः कामतुल्यश्च नारीणां शत्रूणां च यमोपमः कवितालहरितस्य भवेद् गङ्गा प्रवाहत गद्यपत्यमयी वाणी भवेत् देवी प्रसादतः 1100 यावत् पुरश्चरणं मुच्यते पुरश्चर्याविहीनं तु न चेदं फलदायकं न देयं परशिष्येभ्यो दुष्टेभ्यश्च विशेषतः देयं शिष्याय भक्ताय पञ्चत्वं चान्यथाप्नुयात् इदं कवचमज्ञात्वा भजेद्यो बहुलामुखीं शतकोटिं जपित्वा तु तस्य सिद्धिर्न जायते ताराढ्यो मनोजोऽस्य लक्ष्यजपतः प्राप्नोति सिद्धिं परां विद्यां श्रीविजयं तथा सुनियतं धीरं च वीरं वराम् ब्रह्मास्त्राख्यं मनोविलिख्य नितरां भूर्जेष्टगन्धेन वै धृत्वा राजपरं व्रजन्ति खलु ये दासोऽस्ति तेषां नृपः श्रीविश्वसारोद्धारतन्त्रः पार्वतीश्वरसंवादः बगलामुखी कवचम्।